मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 370तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 370तमे पाठे तत्र नुं विसर्जनीय शर्व्यवायेऽपि इत्येतस्मिन् सूत्रार्थे प्रत्येकम् इति ग्रहणं कुतः क्रियते इत्येतस्मिन् विषये अस्माभिः सोदाहरणं तत्र विमर्शः कृतः। तत्र निंस्व निंसे इति लोटः लटः च क्रियापदयोः द्वयोः अनुस्वारसकाराभ्यां व्यवधाने सति द्वितीयसकारस्य षत्वं न भवति। नुं विसर्जनीय शर्षु एकस्मिन् समये कश्चन एकेन एव व्यवधानं केनचन एकेन एव व्यवधानं तत्र कृतं यदि भवति तदा एव तत्र इणकवर्गाभ्यां परतः विद्यमानस्य सकारस्य षत्वं भवति। तदनन्तरं नुं ग्रहणं नुं स्थानिक अनुस्वारोपलक्षणार्थं भवति व्याख्यानात् इति तत्र पठितं। तस्य फलं तु सुहिन्सु पुंसु इति प्रयोगद्वये सकारस्य षत्वं न भवतु इत्येतदर्थम्। सुहिन्सु इत्यत्र नुम् अनुस्वाररूपः नास्ति। पुंसु इत्यत्र अनुस्वारः नुम् रूपः नास्ति। अतः षत्वं न भवति। अतएव न शर्ग्रहणेन गतार्थता इति। नाम शरि एव अनुस्वारस्य अन्तर्भावः भवति, नुं च अनुस्वारोपलक्षणार्थम् इति यदि उच्यते तर्हि शर्ग्रहणेन एव नुमः ग्रहणं अनुस्वाररूपस्य नुमः ग्रहणं भवति, अतः नुं ग्रहणं न कर्तव्यम् इति वक्तुं नैव शक्यते। नुं ग्रहणस्य स्वकीयं भिन्नं प्रयोजनं तत्र अस्ति इति भावः। ततः चिकीर्ष इति शकारान्तः अग्रिमः शब्दः अस्माभिः पठितः। तत्र चिकीः चिकीर्षौ चिकीर्षः रात्सस्य इति नियमः अपि पठितः। चिकीः इत्यादौ सलोपे विसर्गः भवति। ततः बहुवचने तावत् रोहसुपि इति नियमात् विसर्गः न भवति। तत्र चिकीर्षु इति रेफस्य श्रवणं भवत्येव। तदनन्तरम् अग्रिमः शकारान्तः शब्दः अस्माभिः पठितुमारब्धः दोष इति। तत्र दमेर् डोस् इति औणादिकं सूत्रं किञ्चन स्मृतं। डोसि परतः डोसः ओस् इति अवशिष्टः भवति भागः। डित्तुसामर्थ्यात् अभस्यापि टेर्लोपः इति तत्र उच्यते। दम् ओस् तत्र अम् इत्यस्य लोपे सति द ओस् दोस्
इति लभ्यते। तत्र षत्वस्य असिद्धत्वात् ऋत्वविसर्गौ इति उच्यते। प्रथमा विभक्तेः एकवचने यद्रूपं भवति तस्य रूपस्य साधनाय दोः इति रूपं भवति। एतावान् विशेषः अथवा एतावान् विषयः अस्माभिः गते पाठे पठितः। अयञ्च 370तमः पाठः हलन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य 74तमः पाठः अस्माकं क्रमे अग्रे भवति अत्र आरब्धः। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् अस्माभिः लक्षिताः। डित्वसामर्थ्यादिति टेः इति भस्य विहितष्टिलोप इह भत्वाभावेऽपि डित्वसामर्थ्यात् भवति इत्यर्थः। सकारस्य प्रत्ययावयवत्वात् षत्वं दोष इति षकारान्तं रूपं ततः सोर्हल्न्यादिलोपः। एतावत् सिद्धवत्कृत्य आह षत्वस्य असिद्धत्वात् ऋत्वविसर्गौ इति षत्वस्य असिद्धत्वात् ऋत्वे सति विसर्गः। सम्यक् दोः इति रूपं साधितम्। अधुना अग्रे व्याख्याता तु कथयन्नस्ति वा दोषन्निति, परन्तु ततः पूर्वं मूले दोः दोषौ दोषः इत्येवं वर्तते उक्तं। नाम त्रीणि रूपाणि तत्र प्रदत्तानि वर्तन्ते मूले। नाम प्रथमा विभक्तेः एकवचनं तु अस्माभिः साधितमेव दोः इति। द्विवचनस्य रूपं दोषौ। तत्र दोष औ तावदेव दोषौ इति सिद्ध्यति। ततः तत्र दोषः बहुवचने दोष जस् दोष अस् दोषः इति प्रथमा सिद्धा भवति। संबोधने अपि समानरीत्या रूपाणि भेदो नास्ति। हे दोः, हे दोषौ, हे दोषः एवं किल। अग्रे कथयति व्याख्याता इङ्गितं करोति वा दोषन्निति। शसादाविति शेषः मूले पश्यन्तु पद्दन्नो इति वा दोषन्। सूत्रं पठितं किल अस्माभिः पूर्वं। पद्दन्नो मासरन् शसन् योषन् दोषन् यकिञ्चकन्नो दन्ना सञ्चस् प्रभृतिषु एवं किल। अतः तत्र वस्तुतः पद्दन्नो मास् इति यत् सूत्रं पठितं प्रायः प्रतिप्रकरणं तस्य प्रसङ्गः उपस्थितः वा न वा। अजन्तेषु वा हलन्तेषु वा सर्वत्र। यतोहि तत्र तादृशाः शब्दाः सन्ति। अस्तु। तर्हि द्वितीया विभक्तेः एकवचने दोषं, द्विवचने दोषौ, बहुवचने रूपद्वयं। दोषन् इति आदेशपक्षे इत्येकं रूपं, तदभावपक्षे अपरं रूपम्। दोषन् इति आदेशः दोषशब्दस्य स्थाने भवति यदि तर्हि दोषणः इति रूपं भवति। मूले पश्यन्तु दोषणः एवं खलु। पक्षे दोषः इत्यपि भवति। व्याख्याता कथयति शसि दोषन्नादेशे अल्लोपो नः एवं खलु। यूषन् इत्यत्र यथा पठितं तद्वदेव।
इत्यकारलोपे रसाभ्याम् इति णत्वम् इति भावः। एवं किल। दोषन् इत्यत्र षकारात् परतः विद्यमानः यः अकारः तस्य लोपः भवति। रसाभ्यां णोनः समानपद इत्यनेन णत्वं च भवति दोषणः। यूष्णः इतिवत् दोषणः। पक्षे तु दोषः इति मूले उक्तमेव वर्तते, परन्तु तृतीया विभक्तेः एकवचनस्य रूपम् उक्त्वा उक्तं वर्तते। तर्हि द्विवचने दोषणः दोषः मूले पश्यन्तु। दोषणा एतदनन्तरं दोषः इति वर्तते। तद् द्वितीया विभक्तेः बहुवचनस्य रूपम् इङ्गितं कृतं वर्तते। दोषणा अत्रापि तदेव अल्लोपो नः इत्यस्य यत्र यत्र निमित्तं वर्तते तत्र तत्र दोषन्नादेशापक्षे अल्लोपः कर्तव्यः। एवं किल। अतः दोषण पक्षे यत्र दोषन्नादेशो न भवति तत्र दोषा इति। अतः रूपद्वयं दोषणा दोषा। तानि इमानि विकल्परूपाणि मूले एवम् उक्तानि सन्ति। पश्यन्तु। दोषणः दोषणा दोषः दोषा। द्विवचने दोषभ्यां नाम दोषन्नादेशापक्षे न लोपः प्रातिपदिकान्तस्य इत्यनेन न लोपः भवति। दोषभ्यां पक्षे दोर्भ्याम्। एवं किल। बहुवचने दोषभिः दोर्भिः। एवं किल। ततः तत्र चतुर्थी अग्रे भवति। दोषणे दोषे। द्विवचने दोषभ्यां दोर्भ्यां। बहुवचने दोषभ्यः दोर्भ्यः। पंचमी दोषणः दोषः। नाम अहं विकल्पेन रूपाणि वदन्नस्मि सर्वत्रापि। दोषभ्यां दोर्भ्यां दोषभ्यः दोर्भ्यः। षष्ठी दोषणः दोषः। द्विवचने दोषणोः दोषोः दोषणां दोषां। सप्तम्यां त्रीणि रूपाणि भविष्यन्ति। दोषणि दोषणि दोषन्नादेशपक्षे विभाषानिश्चयोः इत्यनेन अल्लोपो नः इत्यस्य विकल्पे सति तत्र दोषणि दोषणि ततश्च दोषन्नादेशः न भवति यस्मिन् पक्षे तत्र दोषी। एवं किल। तर्हि दोषणि दोषणि दोषी एवं त्रीणि रूपाणि अवगन्तव्यानि। द्विवचने दोषणोः दोषोः। बहुवचने दोषसु दोषन्नादेशपक्षे न लोपः भवति। दोषसु बहुवचने तावत् तदभावपक्षे तावत् नाम दोषन्नादेशाभावपक्षे दोषु इति रूपं। तच्च रूपद्वयं व्याख्यात्रा उक्तं वर्तते। दोषु दोषु त्रीणि रूपाणि भविष्यन्ति। दोषन्नादेशपक्षे दोषसु इतरथा दोषु दोषु इति रूपद्वयम् अन्यदपि अत्र लब्धं भवति। एवं किल। यथा पिपठीषु पिपठीषु इति रूपद्वयं साधितं खलु तद्वत् वाशरि इति विकल्पकारणात्। अपि च नुं विसर्जनीय षड्व्यवायेऽपि इति विधानाच्च। सम्यक्। बाहुः इति अर्थः भवति कस्य? दोः इत्यस्य। सम्यक्। ततः अग्रे उच्यते नाम अग्रिमः षकारान्तः शब्दः उच्यते। विवक्ष शब्दं व्युत्पादयति इति। विवक्ष इति अयमपि षकारान्तः वर्तते, परन्तु कथं, का तत्र प्रक्रिया तद् व्युत्पादयति, तत्र व्युत्पत्तिं कथयति। विशेति मूले पश्यामः। विषप्रवेशने प्रविशति इत्यादिषु
यः धातुः प्रयुज्यते सः धातुः अत्र वर्तते। विषप्रवेशने अग्रे उच्यते सन्नन्तात् क्विप्। विष एतस्मात् धातोः कर्मणः समानकर्तृकातिच्छायां वा इत्यनेन सूत्रेण सन् प्रत्ययो भवति। विष स ततः क्विप् प्रत्ययः भवति। कथयति वेष्टुम् इच्छति इति विग्रहे व्याख्यातारं पश्यामः। वेष्टुम् इच्छति इति विग्रहे विषेः सन्नन्ताच्चति सनः कित्वान् लघुपदगुणः हलन्ताच्च इति सनः कित्वात् नाम तेन सूत्रेण सनः किदुद्भावः उच्यते। तच्च सूत्रम् अग्रे पठिष्यते। एवं किल सनः कित्वात् न लघुपदगुणः नाम लघुपदगुणो न भवति इति। एवं किल ततः वेश स नैव लघुपदगुणः न भवति। कुतः ङिति च इत्यस्य उपस्थित्या। अतः विष स इत्येव भवति। संज्ञोः इति द्वित्वं विष स सम्यक्। हलादिशेषः विविष स शकारस्य झल्परकत्वात् व्रश्च इति षः नाम विविष स इत्यवस्थायां व्रश्च भ्रश्च सृजमृज यजराजभ्राजच्छान् षः इत्यनेन सूत्रेण शकारस्य षत्वं विविष स। एवं खलु। तदनन्तरं षडोः कहसि इति षस्य कः। एवं किल विविक् स कथयति प्रत्ययावयवत्वात् सस्य षत्वं विविक् ष। एवं खलु केन आदेशप्रत्यययोः इत्यनेन विविक्ष कषयोः योगे क्ष विविक्ष इति एतावदायातं। कथयति सनाद्यन्ताः इति धातुत्वात् क्विप् सनाद्यन्ता धातवः इत्यनेन धातुत्वात् क्विप् इति भवति। सम्यक्। ततः अतो लोपः विविक्ष नाम तत्र क्विपि परतः अतो लोपः इत्यनेन अकारस्य लोपः भवति। विविक्ष इति षकारान्तं रूपम् इत्यर्थः। एवं किल अग्रे कथयति कत्वस्येति मूले पश्यन्तु। कत्वस्य असिद्धत्वात् संयोगान्तलोपः कथयति विवक्ष इत्यस्मात् व्याख्याता कथयति विवक्ष इत्यस्मात् सोः हल्ङ्यादिलोपे नाम सुप्रत्ययः क्रियते। विविक्ष सु हल्ङ्यादिलोपो भवति। विविक्ष षकारस्य संयोगान्तलोपः। सम्यक्। एवं किल अग्रे कथयति स्कोः संयोगाद्योरन्ते च इति ककारलोपस्तु न शङ्क्यः। विविक्षसु इत्यत्र अस्माभिः षकारस्य तु संयोगान्तस्य लोपः इत्यनेन लोपः कृतः। तदनन्तरं विविक्ष कृष नाम कष अनयोः संयोगः वर्तते खलु। अतः स्कोः संयोगाद्योरन्ते च इत्यनेन ककारस्य लोपः भवतु। सूत्रं चेदम् अस्माभिः पूर्वं पठितं। सः लोपस्तु न शङ्क्यः। कुतः कथयति संयोगादिलोपे कर्तव्ये षाढोः कहसि इति कत्वस्य असिद्धत्वात् इत्यर्थः। एवं किल
संयोगादिलोपे कर्तव्ये सति तत्र षडोः कहसि संयोगादिलोपः नाम तत्र स्कोः संयोगाद्योरन्ते च इति एवं किल। प्रकृतसूत्रस्य दृष्टौ षडोः कहसिः इति यद् वर्तते तस्य असिद्धत्वं भवति। अष्टमाध्यायस्य द्वितीयपादस्य 29 सूत्रं संयोगादिलोपः नाम स्कोः संयोगाद्योरन्ते च इति। षडोः कहसि इति तु तस्मिन्नेव पादे 41 सूत्रं वर्तते। सम्यक्। तर्हि त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वात् प्रकृते संयोगादिलोपदृष्ट्या ककारः एव नास्ति यदि तर्हि लोपः कस्य कर्तव्यः? इत्यस्ति। यतोहि ककारः कस्य स्थाने विहितः? षकारस्य स्थाने खलु विहितः। तर्हि ष परन्तु किं कथयति? स्कोः इति ककारलोपस्तु न शङ्क्यः विवक्ष इत्यतः पूर्वं किमुक्तवान्? षकारस्य संयोगान्तलोपः विवक्ष एवं सत्यं संयोगादिलोपे कर्तव्ये षडोः कहसि इति कत्वस्य असिद्धत्वात्। परन्तु भोः अत्र स्कोः संयोगाद्योरन्ते च इत्यनेन विवक्ष इत्यत्र यः ककारः वर्तते तस्य ककारस्य लोपः किल आशङ्क्यते वा न वा? सः ककारः तत्र नाम तस्य ककारस्य स्थाने षडोः कहसि इत्यनेन ककारः न विहितः वर्तते। नाम षडोः कहसि इति सूत्रविधानात् सः ककारः न लब्धः वर्तते वा न वा? नैव, तेनैव लब्धः वर्तते खलु। विवकस् सत्यम् अहमेव भ्रान्तः। तेनैव लब्धः। यदि ष आसीत् तस्य षत्वं विहितं विषधातोः, तस्य षडोः कहसि इत्यनेन कत्वं विहितं। विवक् आम् यः षकारः अन्ते श्रूयमाणः वर्तते सः तु सनः सकारः वर्तते। सनः सकारः आसीत् तस्य षत्वं विहितम् अस्माभिः। सम्यक् तर्हि सम्यगेव उच्यते। तर्हि तदेव नाम प्रकृते यः ककारः वर्तते सः ककारः वस्तुतः केन विहितः? षडोः कहसि इत्यनेन विहितः। यः पूर्वं षकारः आसीत् ततः अपि पूर्वं षकारः आसीत् विषधातोः विविश इत्यवस्थायाम्। अतः तत्र अधुना नाम तत्र कत्वमेव नास्ति। कत्वं नास्ति तर्हि तत्र षकारः एव दृश्यते। केन? स्कोः संयोगाद्योरन्ते च। षकारादित्वं यदि षकारः संयोगस्य आदौ वर्तते तस्य लोपविषये तु न उच्यते। केन? नाम तस्य लोपस्तु न उच्यते। केन? स्कोः संयोगाद्योरन्ते च इत्यनेन। अतः तत्र षत्वं नाम प्रकृते संयोगादिलोपः न शङ्कनीयः इति अभिप्रायः वर्तते मूले उक्तस्य वचनस्य। कत्वस्य असिद्धत्वात् संयोगान्तलोपः इत्येतस्य वचनस्य। सम्यक्। ततः
व्रश्चेति ष इति। अग्रे उक्तवान् खलु मूले व्रश्च इति शः। एतां प्रक्रियां यद्यपि पूर्वम् उक्तवान् अस्ति एषः कः व्याख्याता, कथयति संयोगान्तलोपे सति सकारस्य निमित्तस्य निवृत्त्या, एवं खलु न, संयोगान्तलोपः जायते, षकारस्य लोपः जायते, सम्यक्। सकारस्य निमित्तस्य निवृत्त्या नाम सकारः एव ततः गतः यदि कत्वस्यापि निवृत्तौ, तर्हि षडोः कहसि इत्यनेन तत्र व्रश्च भ्रश्च इत्यनेन विषधातोः यः षकारः कृतः तस्य कत्वमपि न भवति। सः षकारत्वेन एव तत्र तिष्ठेत्। कुतः? निमित्तापाये नैमित्तिकस्याप्यपायः। यतोहि सकारे परतः एव खलु षत्वम् अस्य वा न वा? यदि संयोगान्तलोपद्वारा सः सकाररूपः षकारः एव लुप्तः, पश्चात् आदेशप्रत्ययोः इत्यनेन तत्र षकारः आगच्छति खलु, स एव यदि लुप्तः, तर्हि कथं वा तत्र षत्वम् अर्हति भवितुं? क्षन्तव्यः। आम्, षडोः कहसि इत्यनेन षत्वं भवितुम् अर्हति अर्हति भवितुम्, अर्थात् न भवितुम् अर्हति। षत्वं न कत्वं, केन? षडोः कहसि इत्यनेन। कस्य स्थाने? षकारस्य स्थाने। यदि ककारः एव नास्ति तर्हि तत्र षकारोऽपि नास्ति। षकारः नास्ति यदि तर्हि षकारः एव वर्तते, तालव्यः। तस्य च कत्वं भवितुं नार्हति। तर्हि अन्ततः किम् अवशिष्टम् अधुना? अन्ततः नाम तत्र संयोगान्तलोपे सति, एवं खलु? तदेव उक्तं खलु, संयोगान्तलोपे सति सकारस्य निमित्तस्य निवृत्त्या कत्वस्य निवृत्तौ, नाम षडोः कहसि इत्यनेन कत्वं यद् विधीयते षकारस्य स्थाने झल् परत्वनिवृत्त्या, एवं खलु? झलपरकत्वं न लभ्यते। पूर्वप्रवृत्तषत्वस्यापि निवृत्तौ, नाम पूर्वं यत् प्रवृत्तं षत्वं, केन विहितं तत् षत्वं? व्रश्च भ्रश्च इत्यादिना, तस्यापि निवृत्तिः भवति खलु। पदान्तत्वात्, नाम इदानीं नाम पूर्वं व्रश्च भ्रश्च इत्यनेन यत् षत्वं विहितं तत् झलपरकत्वात् विहितम्, एवं खलु? अधुना तु तत्र झलपरकत्वं न भवति इति कृत्वा तत्र पूर्वं प्रवृत्तं यत् षत्वं तदपि न तिष्ठति। अतः कथयन्नस्ति पदान्तत्वात् व्रश्च भ्रश्च इति शस्य शः, नाम अधुना पदान्तत्वात् प्रकृते व्रश्च भ्रश्च इत्यनेन षकारस्य षत्वं भवति इति। एवं किल? नाम पूर्वं झलपरकत्वं कस्मात्? नाम सः झल् कः आसीत् पूर्वं? यत् पुरस्कृत्य विष इत्यस्य षकारस्य षत्वं विहितमासीत्, सनः सकारः सः आसीत्, झल् रूपः। सः तु अधुना नास्ति। सोऽपि अधुना यदि नास्ति तर्हि झलं सनः सकाररूपं झलं निमित्तीकृत्य विष इत्यस्य षकारस्य यत् तत्र
षत्वं विहितं व्रश्च व्रश्च इत्यादिना तस्यापि निवृत्तिः जाता। अतः अधुना पुनः अन्ततः किं लब्धमस्ति हस्ते? विविश इत्येव लब्धं। सम्यक्। परन्तु पुनः तेनैव सूत्रेण इदानीमत्र षत्वं भवति। कुतः? पदान्तत्वात्। यतोहि झलिपदान्ते इति उच्यते। तत्र झलपरकत्वं वा अपेक्षितं, पदान्तत्वं वा अपेक्षितं, पदान्तत्वं च प्रकृते अस्ति एव। अतः कथयति पदान्तत्वात् व्रश्च इति शस्य शः इत्यर्थः। मूले यदुक्तं तद्विषये कथयन्नस्ति। व्रश्च इति शः नाम पदान्तत्वात् शकारस्य स्थाने षत्वं प्रकृते भवति इति भावः। तर्हि किं लब्धं? विविष् इति लब्धम्। अग्रे कथयति जस्तुचर्त्वे इति मूले उक्तं खलु। जस्तुचर्त्वे कथयति शस्य जस्त्वेन डः विविड् तस्य चर्त्वो विकल्पः इत्यर्थः। एवं किल? तर्हि विविट् विविड् इति रूपद्वयं तत्र सिद्धं भवति। एवं किल? ततः तत्र अन्यानि रूपाणि नाम द्विवचनस्यापि रूपं मूले प्रदत्तं वर्तते। विविक्षौ एवं खलु? मूलतः शब्दः कः? विविष। व्रश्च व्रश्च इत्यादि सर्वं विधाय विविष। यतोहि षकारान्तान् वयं स्मः पठन्तः। विविष सन् विविक्ष इति अस्ति मूलशब्दः। विविष इति न विविक्ष इति। औ मेलनेन विविक्षौ इति सिद्धं भवति। अत्र तदेव षडोः कहसि इत्यादिकं सर्वं वर्तते। आदेशप्रत्ययोः इत्यनेन सकारस्य षकारश्च भवति। बहुवचने विविक्षः एवं खलु? इति प्रथमा संबोधने हे विविट् हे विविड् रूपद्वयं। बहुवचने द्विवचने हे विविक्षौ हे विविक्षः इति रूपद्वयं। वेष्टुम् इच्छति यः सः विविट् भवति। प्र उपसर्गं योजयामः यदि प्रविविट् इति भवेत्। प्रवेष्टुम् इच्छति यः सः प्रविविट् प्रविविड् इति वा। सम्यक्। अग्रे कथयति स्कोर् इति नैव आदौ रूपाणि वदामः। अस्य अन्यासु विभक्तिषु अपि सकृद्रूपाणि वदामः। द्वितीया विविक्षं विविक्षौ विविक्षः। यद्यपि मूले व्याख्यायां वा अन्यानि रूपाणि न दत्तानि तथापि वयं वदामः। तृतीया विविक्षा विविड्भ्यां विविड्भिः। चतुर्थी विविक्षे विविड्भ्यां विविड्भ्यः। पंचमी विविक्षः विविड्भ्यां विविड्भ्यः। षष्ठी विविक्षः विविक्षोः विविक्षां। सप्तमी विविक्षि विविक्षोः विवित्सु विवित्सु। दहसि धुट् इति स्मर्तव्यं सप्तमी बहुवचने। इमानि रूपाणि अस्य षकारान्तस्य विविक्ष इत्येतस्य सिद्धानि भवन्ति। सम्यक्। इदानीम् अग्रे अन्यः कश्चन षकारान्तः शब्दः उच्यमानः वर्तते। तद्विषये पश्यामः किं कथयति इति। यद्यपि तट् तड् गोरट् गोरड् इत्यादीनि रूपाणि अग्रे साधनीयानि वर्तन्ते। तक्ष् इति एकः षकारान्तः शब्दः अत्र गृहीष्यते। तदनन्तरं गोरक्ष् इति अपरश्च षकारान्तः शब्दः अत्र स्वीक्रियमाणः वर्तते चिन्तनाय। भवतु।
कथयति व्याख्याता स्कोर् इति इङ्गितं करोति। स्कोर् इति मूले पश्यामः। स्कोः इति कलोपः इति। किमर्थमिदं वदन् वर्तते, कस्य शब्दस्य विषये वदन् अस्ति, तत् व्याख्यात्रा स्पष्टीक्रियमाणं वर्तते। कथयति तक्षुतनूकरणे कश्चन धातुः, उदित् सः धातुः, तक्षु तनूकरणे इत्येतस्मिन् अर्थे च भवति सः धातुः। कथयति अस्मात् क्विप्, नाम अस्मात् धातोः तत्र क्विप् प्रत्ययो भवति। ऊकारस्य तु इति संज्ञा भवति। तक्ष नाम षकारान्तः अयं धातुः तक्ष क्विप्, क्विपः सर्वलोपो भवति। क्विप् कृत्, अतः कृदन्तत्वात् कृत्तद्धितसमासश्च इत्यनेन प्रातिपदिकसंज्ञा भवति। सम्यक् अग्रे उच्यते ततः सोर् हल्ङ्यादिलोपे, नाम सुप्रत्ययः यः वर्तते तस्य हल्ङ्यादिलोपे सति स्कोः इति कलोपे सुप्रत्ययस्य हल्ङ्यादिलोपे सति किमवशिष्टं, तक्ष इत्येव अवशिष्टं। ततः स्कोः संयोगाद्योरन्ते च, मूले उक्तं खलु स्कोः इति कलोपः, स्कोः संयोगाद्योरन्ते च इत्यनेन ककारस्य नाम धातौ विद्यमानः कषकारयोः यः संयोगः, तत्संयोगस्य आदिः यः ककारः, तस्य ककारस्य लोपः भवति इति भावः। एवं किल। कलोपे षस्य जष्ट्वेन डः, नाम तत्र यः षकारः वर्तते तस्य षकारस्य जष्ट्वेन डत्वं भवति। एवं किल। तड् इति एतावदायाति। तदनन्तरं तस्य चर्त्वविकल्पः इत्यर्थः। एवं किल। ततः चर्त्वविकल्पे सति तट् तड् इति रूपद्वयं सिद्धं भवति। सम्यक्। अग्रे मूले तक्षौ तक्षः इति रूपद्वयम् इतोपि प्रदत्तं, नाम प्रथमाविभक्तेः द्विवचनस्य बहुवचनस्य च रूपद्वयं प्रदत्तं। समीचीनं। तत्र संबोधने हे तट्, हे तड्, हे तक्षौ, हे तक्षः। द्वितीयायां हे क्षन्तव्य तक्षं तक्षौ तक्षः। तृतीयायाः एकवचने तक्षा द्विवचनस्य रूपं कथयति व्याख्याता तड्भ्याम्। एवं किल। नाम जष्ट्वं भविष्यति, पदान्तत्वं वर्तते, अतः स्वादिष्वसर्वनामस्थाने इत्यनेन पदत्वं वर्तते, अतः पदान्तकार्यमत्र भविष्यति। षकारस्य स्थाने जष्ट्वेन डकारः लप्स्यते। बहुवचने तड्भिः। तृतीयायां तक्षा तड्भ्यां तड्भिः। चतुर्थ्यां तक्षे तड्भ्यां तड्भ्यः। पंचम्यां तक्षः तड्भ्यां तड्भ्यः। षष्ठ्यां तक्षः तक्षोः तक्षां। सप्तम्यां तक्षितक्षोः व्याख्याता कथयति तट्सु तट्सु, नाम तदेव डहसि धुट्, धुटः विकल्पात् रूपद्वयं तट्सु तट्सु। धुटः पक्षे वा तदभावपक्षे वा खरिच इति विशेषः। धुटः पक्षे द्विः खरिच इति भविष्यति। आदौ तत्र धुटः धकारस्य चर्त्वार्थं, तदनन्तरं शब्दस्यास्य डकारस्य चर्त्वार्थम्। एवं किल। किञ्च संयोगान्तलोपः
अपि तत्र द्रष्टव्यः सुप्रत्यये परतः इति भावः भ्यामादौ च सर्वत्र यतो हि पदत्वं लभ्यते अतः भवतु नाम इति कश्चन अन्यः षकारान्तः शब्दः। अधुना अन्यः कश्चन षकारान्तः शब्दः उच्यमानः वर्तते। व्याख्याता तत्र इङ्गितं करोति गोरडिति मूले पश्यन्तु गोरट् गोरड् गोरक्षौ गोरक्षः एवं रूपाणि दत्तानि सन्ति खलु। कथम् इमानि सिद्ध्यन्ति? कः अत्र षकारान्तः शब्दः इति चेत् व्याख्याता कथयति रक्षपालने। कः धातुः? रक्षपालने इत्यस्मात् नाम अस्मात् धातोः कर्मण्युपपदे अणिप्राप्ते नाम कर्म किं गावः अथवा गौः गां रक्षति इति गोरट् अथवा गोरड् कथयति कर्मण्युपपदे अणिप्राप्ते नाम अण तत्र प्राप्तः भवति। ततश्च कथयति आम् वासरूपन्यायेन क्विपि नाम क्विबपि भवति। अण तु भवेदेव क्विबपि भवति। कुतः? वासरूपन्यायेन वासरूपो स्त्रियाम् अस्मिन् धातोः अधिकारे असरूपाः ये सन्ति प्रत्ययाः ते विकल्पेन बाधकाः भवन्ति इति भावः। अणः क्विपः च असरूपत्वं वर्तते एवं किल। यद्यपि तत्सूत्रं न पठितं किञ्चिदिव अत्र चर्चितं व्याख्यात्रा अतः किञ्चिदिव तस्य सूत्रार्थः मया उक्तः विस्तरेण तु अस्माभिः कृताम् आरम्भे पठिष्यते नाम कृदन्तप्रकरणस्य आरम्भे इदं पठिष्यते सम्यक्। तच्च अनुपदमेव स्पष्टी भविष्यति अनन्तरमेव स्पष्टी भविष्यति इत्यर्थः। अस्तु कथयति वासरूपन्यायेन क्विपि सुबुत्पत्तौ तक्ष शब्दवत् रूपम् नाम यथा तक्ष शब्दस्य रूपाणि साधितानि खलु तद्वदेव अत्रापि रूपाणि परिवर्तनं नास्ति इति भावः। तर्हि कथं? प्रथममूले दत्ता एव सम्बोधनं कथं? तत्र हे गोरट् हे गोरड् हे गोरक्षौ हे गोरक्षः द्वितीय गोरक्षं गोरक्षौ गोरक्षः तृतीय गोरक्षा गोरड्भ्यां गोरड्भिः चतुर्थी गोरक्षे गोरड्भ्यां गोरड्भ्यः पंचमी गोरक्षः गोरड्भ्यां गोरड्भ्यः षष्ठी गोरक्षः गोरक्षोः गोरक्षां सप्तमी गोरक्षी गोरक्षोः गोरट्सु गोरट्सु इति रूपद्वयं सप्तमी बहुवचने ज्ञेयम्। सम्यक्। इदानीम् अत्र कतिपये सैद्धान्तिकाः विचाराः उच्यमानाः सन्ति। प्रथमाविभक्तेः एकवचने तावत् तक्ष अपि च रक्ष इत्यनयोः गोरक्ष इत्यनयोः शब्दयोः तट् तड् गोरट् गोरड् इत्येवं रीत्या विकल्पसहितानि रूपाणि साधितानि परन्तु तत्र तक् तग् गोरक् गोरग् इत्येवमपि रूपाणि भवन्ति। तद्विषये अग्रे अस्माभिः पठिष्यते सम्यक्। किं तदर्थम् अग्रे कथयन्नस्ति व्याख्याता इति पश्यामः। मूलं प्रति इङ्गितं करोति तक्षिरक्षिभ्यामिति। तत्र
मूले एकवारं पङ्क्तिं पठित्वा आगच्छामः। तक्षिरक्षिभ्यां ण्यन्ताभ्यां क्विपि तु स्कोः इति न प्रवर्तते। इदानीं तटतड् इत्यत्र अस्माभिः यः धातुः स्वीकृतः कः, तक्षधातुः, नाम तक्षूतनुकरणे तस्य सः उदित् अतः तक्ष इत्येव अवशिष्यते। सः धातुः। गोरक्ष इत्यत्र च गो इति उपपदपूर्वकः यः रक्षधातुः, ततः णिच् प्रत्ययः यदि क्रियते, प्रेरणार्थकः णिच्, तदा तक् तग् गोरक् गोरग् इत्येवं रीत्या रूपाणि तत्र लभ्यन्ते। सम्यक्। कथं लभ्यन्ते? तत्र प्रक्रिया सिद्धान्तपूर्वकम् अस्माभिः वर्तते ज्ञेया। समीचीनं। तत्र तदेव उच्यते, नाम मूले पश्यन्तु, तक्षिरक्षिभ्यां ण्यन्ताभ्यां क्विपि तु स्कोः इति न प्रवर्तते, नाम स्कोः इत्यस्य प्रवृत्तिः न भवति इति। पश्यामः, व्याख्यातारम् अनुसरामः। अस्याः पङ्क्तेः इतोपि विस्तरेण ज्ञानः या कथयति। इकानिर्देशोऽयं नाम तक्षिरक्षिभ्यां, तक्षिरक्षि इति यः इकारः श्रूयते तस्य इकानिर्देशः कृतः वर्तते मूले ग्रन्थकारेण। एवं खलु कथयति। तक्षरक्षधातुभ्यां पङ्क्तेः अर्थं बोधयति। तक्षरक्षधातुभ्यां हेतुमति च इति णिच्, हेतुमति च इत्यनेन णिच् भवति। चकारः इत्, तत्र णिचि नाम णिच् प्रत्यये यः चकारः वर्तते तस्य इत् संज्ञा भवति। चुटु इति णकारः इत्, णिचि यः णकारः वर्तते तस्यापि इत् संज्ञा भवति। किमवशिष्टम्? इ इत्येव खलु अवशिष्टं। कथयति। ततः सनाद्यन्ताः इति धातुत्वात्, अर्थात् सनाद्यन्ताः धातवः इत्यनेन सूत्रेण धातुत्वं भवति। नाम तत्र तक्ष इ, रक्ष इ, तक्षिरक्षि इति णिजन्तं लभ्यते। एवं खलु। यद्यपि व्याख्यात्र पूर्वमुक्तं यत् मूले तक्षिरक्षि इति इकानिर्देशः कृतः वर्तते, नाम धातोः निर्देशाय, धातोः निर्देशाय इक् प्रत्ययः आश्रितः वर्तते। कृत् इक् इति इक्ष्तिपौ धातुनिर्देशे इत्यादि उच्यते खलु। यद्यपि ण्यन्तयोः अपि ग्रहणं कृतवान् स्यात् मूले ग्रन्थकारः इत्यपि वक्तव्ये अथवा इति कथने अपि दोषः नास्ति। यतोहि ण्यन्तोऽपि तक्षिरक्षि इत्येव लभ्यते। ण्यन्तमपि धातुद्वयं तक्षिरक्षि इत्येव लभ्यते। किञ्च वदन्नपि अस्ति मूले किं ण्यन्ताभ्यां। व्याख्यात्रा यदुच्यते तत्रापि दोषः अस्ति इति नास्ति। कोऽर्थः? नाम तक्षरक्ष इति एतद्धातुद्वयं ण्यन्तत्वात् ण्यन्तत्वेन यदा प्रयुज्यते तदा स्कोः संयोगाद्योरन्त इत्यादिकं न भवति इति अन्वयः। अस्तु, नाम उभयथापि दोषो नास्ति। नाम इकानिर्देशार्थं तत्र इक् केवलः धातोः निर्देशार्थं ग्राह्यः। एवं किल, अन्यत् प्रयोजनं नास्ति तस्य। भवतु, अन्यदपि स्यात्, सद्यः नास्ति। अस्तु, सद्यः नाम अस्मिन् विचारे नास्ति। अस्मिन् विचारे तु तक्ष नाम षकारान्तः धातुः, रक्ष नाम षकारान्तः धातुः, तस्मात् णिच् प्रत्ययं यदा कुर्मः तदा तक्षिरक्षि इति लभ्यते इत्येव अस्माभिः बुद्धौ स्थापनीयम्। सम्यक्।
अग्रे उच्यते तक्षरक्षधातुभ्यां हेतुमति चैति णिच् चकारः इति चुटु इति णकारः एतद् पठितम् णकारः इति ततः सनाद्यन्ताधातुः इति धातुत्वात् कस्य धातुत्वं तक्षी रक्षी अनयोः द्वयोः सनाद्यन्ताधातवः इत्यनेन सूत्रेण धातुसंज्ञा भवति। सम्यक्। ततः कथयति णेर् नाम क्विप् क्विप् विधीयते कर्तरि क्विप्। तर्हि अत्र प्रेरणार्थो वर्तते साक्षात् तथैव यथा पठति पाठयति एवं किल। तर्हि तद् तक्षणं यः कारयति सः अर्थः विवक्षितः। अधुना गोरक्षणं च यः कारयति स च अर्थः विवक्षितः अत्र। तर्हि तदेव रक्षसन्दर्भे गो इति उपपदमपि अत्र स्वीकर्तव्यं। सम्यक्। गोरक्षी इत्थं सम्यक् कथयति सनाद्यन्ताः णेर्णिटिति णिलोपे नाम क्विपि परतः कर्तरि क्विप् विधीयते तस्मिन् परतः णेर्णिटि किमुच्यते तेन अनिडादौ आर्धधातुके परतः णेर्लोपः भवति। अनिडादिः आर्धधातुकः आर्धधातुकसंज्ञकः अत्र क्विप् अस्ति परतः अतः णेः लोपः भवति। सम्यक्। णिलोपे क्विपि लुप्ते नाम क्विपः तत्र लोपे जाते तक्षरक्ष इति षकारान्ते रूपे नाम क्विपः सर्वलोपः भवति अन्ततः किमवशिष्टं तक्षरक्ष रक्ष नाम गोरक्ष इति एवं किल। कथयति ततः सुलोपे नाम सुप्रत्ययः आयाति एवं खलु। सुलोपे सति संयोगान्तलोपापवादः संयोगान्तस्य लोपः इत्यस्य अपवादः भवति खलु संयोगादिलोपः। कः सः स्कोः संयोगाद्योरन्ते च स्कोः संयोगाद्योरन्ते च इति ककारस्य लोपो न प्रवर्तते इत्यर्थः। तेन तक्षगोरक्ष इत्यत्र च ककारस्य लोपः न भवति। कुतो न भवति कथयति कारणं कथयति णिलोपस्येति मूले अवलोक्यतां णिलोपस्य स्थानिवद्भावात् एवं किल। नाम णिलोपः यः वर्तते सः स्थानिवद्भावं प्राप्य तत्र उपस्थितं भवति एवं किल। स्थानिवद्भावम् अवाप्य यदि णिलोपः तत्र उपस्थितः भवति तर्हि प्रकृते पदान्तसंयोगः न लभ्यते। तस्मात् पदान्तसंयोगाभावात् अथवा झलपरकसंयोगाभावात् स्कोः संयोगाद्योरन्ते च इत्यस्य प्रवृत्तिः न भवति इति भावः। परन्तु स्थानिवद्भावः केन इति चेत् तत्र कथयति णेर्निटि इति णिलोपस्य अचः परस्मिन् इति स्थानिवत्वादित्यर्थः एवं खलु। परनिमित्तः अजादेशः क्विप् निमित्तः अजादेशः नाम णेः लोपादेशः स्थानिवत् स्यात् नाम णिवत् स्यात् नाम ईवत् स्यात् णि इत्यस्य इ अवशिष्यते खलु पूर्वत्वेन दृष्टस्य विधौ कर्तव्ये ततः पूर्वं प्रकृते संयोगादिलोपविधिः दृश्यमानः वर्तते तस्मिन् विधौ कर्तव्ये। सम्यक्। स च स्थानिवद्भावेन लब्धः यदि तर्हि संयोगान्तलोपोऽपि नास्ति तस्य अपवादः संयोगादिलोपोऽपि नास्ति इति भावः। सम्यक्। अग्रे उच्यते व्याख्यात्रा मूलं प्रति इङ्गितं क्रियते तस्य दोष इति तस्मादिति मूले पङ्क्तिः पठनीया। पूर्वत्रासिद्धेन स्थानिवत् इति द्विह नास्ति। पूर्वं पठितं खलु अस्माभिः वार्तिकं नाम पूर्वत्रासिद्धे स्थानिवद्भावः न प्रवर्तते भोः अतः णिलोपः स्थानिवद्भावेन अत्र नैव लप्स्यते। तस्मात् संयोगान्तलोपापवादः संयोगादिलोपः अत्र प्रवर्तेत एव।
तत्तु इह नास्ति, तदुच्यते, तदत्र नास्ति। कुतः नास्ति? यतोहि तस्य एव नियामकम् अथवा प्रतिषेधकं वार्तिकम् अस्माभिः तत्र पठितं। किं? तस्य दोषस्संयोगादिलोपलत्वणत्वेषु इति। एवं किल? एवं खलु? नाम तस्य दोषः न पूर्वत्रासिद्धेन स्थानिवत् इति संयोगादिलोपे कर्तव्ये, लत्वे कर्तव्ये, णत्वे च कर्तव्ये नैव प्रवर्तते, दोषो भवति इति पूर्वम् अस्माभिः पठितं वर्तते। अतः स्थानिवद्भावः अत्र भवत्येव इति भावः। एवं खलु? मूले ततः अग्रे उक्तं तस्मात् संयोगान्तलोप एव इति। एवं खलु? नाम स्कोः संयोगाद्योरन्ते च इत्यस्य अप्रवृत्तेः इत्यर्थः। एवं खलु कथयति? आम् आं, तर्हि अत्र विचारणीयः विषयः कः? आं, संयोगान्तलोपस्तु भवत्येव। संयोगान्तलोपे कर्तव्ये प्रकृते स्थानिवद्भावः च निषिध्यते इत्यपि स्मर्तव्यं। यतोहि लोपसन्दर्भे अचः परस्मिन् पूर्वविधौ इत्यस्य प्रवृत्तिः नास्ति किल? वा न वा? तत्र परनिमित्तः अजादेशः नाम पूर्वत्वेन दृष्टस्य कश्चन विधिः तत्र संयोगान्तलोपे कर्तव्ये कार्यः इति नास्ति खलु। अतः तत्र तु किञ्च तस्य दोषः संयोगादिलोपलत्वणत्वेषु इत्यत्र संयोगान्तविषयः न चर्चितः, संयोगादिविषयः चर्चितः। अतः तत्र तु स्थानिवद्भावः न भवति, स्थानिवद्भावः न भवति इति कृत्वा संयोगान्तलोपः भवत्येव इति भावः। सम्यक्। अतः षकारः गच्छति चेत् किम् अवशिष्यते? तक् गोरक् इति अवशिष्यते। सम्यक् कथयति व्याख्याता अग्रे सति च षकारस्य संयोगान्तलोपे ककारस्य जस्त्वचर्त्वे, नाम ककारस्य जस्त्वेन गकारः भवति, तग् गोरग्, ततः विकल्पेन चर्त्वं भवति, तक् तग्, गोरक् गोरग् इति अभिप्रेत्याह किमाह तक् तग् गोरक् गोरग् इति। तर्हि ण्यन्तानां सन्दर्भे अथवा ण्यन्तयोः अनयोः सन्दर्भे अस्माभिः अत्र अयं विवेकः कर्तव्यः। सम्यक्। तर्हि प्रथमाविभक्तौ तत्र तक् तग् गोरक् गोरग् द्विवचने बहुवचने च एषः विषयः नास्ति। यत्र पदान्तत्वं लप्स्यते तत्रैव अयं विषयः वर्तते, संयोगान्तलोपः। अतः तत्र तक्षौ तक्षः, गोरक्षौ गोरक्षः इत्येवं रूपाणि भविष्यन्ति। सम्बोधने आदौ तक्ष इत्यस्यैव रूपाणि वदामः, सम्बोधने हेतक् हेतग्, एवं खलु? हेतक्षौ हेतक्षः द्वितीया, तक्षं तक्षौ तक्षः तृतीया, तक्षा तग्भ्याम् इति स्मर्तव्यम्। अत्र संयोगान्तलोपः भविष्यति, षकारलोपः भविष्यति। तग्भ्यां तग्भिः चतुर्थी, तक्षे तग्भ्यां तग्भिः पंचमी, तक्षः तग्भ्यां क्षन्तव्य चतुर्थी बहुवचने तग्भ्यः पंचमी, तक्षः तग्भ्यां तग्भ्यः षष्ठी, तक्षः तक्षोः तक्षां सप्तमी, तक्षि तक्षोः तक्षु तक्षु षकारस्य लोपः जातः, ककारात् परतः स इत्यस्य षकारः सत्यं, तक्षु इत्येव रूपम्।
सम्यक्। एवमेव गोरक् गोरग् गोरक्षौ गोरक्षः इति प्रथमं, हे गोरक् हे गोरग् हे गोरक्षौ हे गोरक्षः इति सम्बोधनं, गोरक्षं गोरक्षौ गोरक्षः द्वितीया, तृतीया गोरक्षा गोरग्भ्याम् इति अवधानं कर्तव्यं, गोरग्भिः चतुर्थी, गोरक्षे गोरग्भ्यां गोरग्भ्यः पञ्चमी, गोरक्षः गोरग्भ्यां गोरग्भ्यः षष्ठी, गोरक्षः गोरक्षोः गोरक्षां सप्तमी, गोरक्षि गोरक्षोः गोरक्षु इत्येवम् अत्र रूपाणि ज्ञातव्यानि। सम्यक् इति कश्चन विशेषः। अद्यतनपाठः अत्रैव उपसंह्रियते। अन्यः अपि कश्चन षकारान्तः शब्दः चर्चनीयः वर्तते, स च अग्रिमे पाठे। मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 74तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।